राधे। आं श्वश्रु। भवती किं करोति? अहं काफीं करोमि। काफी करोति वा? आं श्वश्रु, अहं काफीं करोमि। मया न दृष्टं क्षीरम् उत्फुल्लं जातम्। क्षीरम् उत्फुल्लं न किञ्चित् दोषः तत्र। उत्फुल्लं क्षीरं तु स्वल्पेन प्रयत्नेन क्षालितुं शक्यं, किन्तु मनः मा उत्फुल्लं भवतु। मनः अधिकम् उत्तेजितं भवति चेत् दुःखम् अनुभवोक्तव्यं स्यात्। सावधानं राधे। आं श्वश्रु। स्वीकरोतु श्वश्रु। काफी अतिशयं मधुरा। भवती काफी करोति चेत् बहु सुगन्धः आगच्छति राधे। अत्र मम वैशिष्ट्यं किमपि नास्ति श्वश्रुः। भगवद्गीता उक्तवती कर्तृत्वं मम नास्ति, केवलं निष्कामकर्म कुर्मः। अतः अहं काफीम् अपि ध्यानपूर्वकं करोमि श्वश्रु। ओहो, एषा काफी तु बहु उत्तमा अस्ति। श्वश्रु, अहं निस्वार्थकर्म अकरवम्, किन्तु भवती तु काफी मोहे पतिता। पश्यतु श्वश्रु। आगच्छतु मातृश्वास, उपविशतु। एकं निमिषं प्रतीक्षताम्, अहं काफीम् आनयामि। न राधे, मामपि तव श्वश्रु इव काफी मोहे अपातयिष्यति वा? युवां वार्तालापं कुरुतः अहं यन्त्रे वस्त्रप्रक्षालनं करोमि। वस्त्राणि मलिनानि, अधिकफेनकचूर्णं स्थापयतु राधे। आं श्वश्रूः, अहम् अधिकमेव स्थापयामि। यथा वस्त्रेषु मालिन्यं नश्यति तथा मनसा मालिन्यमपि वेदान्ततत्त्वज्ञानात् नश्यति। अतः एव भवत्यः वेदान्तकुटुम्बः इति कथ्यन्ते। गृहकार्यं कुर्वन्त्यः तत्त्वविचारमपि कुर्वन्ति। भवत्योः सदृशी नान्ये।